सत्यसनातन धर्मस्य स्थापनाय दिवारात्रौ सेवायां व्यस्तः आदरणीयः श्री शास्त्री जी व्याख्यातवान् यत् कालमार्गे यदा पृथिवी माता कोटिकोटियोजनयात्रा सहस्रवर्षपर्यन्तं सम्पन्नं करोति तथा च अस्मिन् मृत्युलोके अपि सा द्विसहस्रवर्षेषु कोटिकोटियोजन यात्रां सम्पन्नं करोति तदा अस्मिन् सम्पूर्णे मार्गे वर्तमानकालः अतीव अद्वितीयः भवति अस्ति च। यतः एषः मनुष्यस्य ईश्वरस्य च मिलनकालः भवति अस्ति च। प्रथमवारं पुरुषः तां जनयन्तं स्त्रियं पश्यति। अनृतसत्ययोः विग्रहकालोऽयं च। आत्मानः प्लूटोतः अत्र पर्यन्तं यात्रायाः फलं प्राप्तुं समयः भवति अस्ति च। एषः एव समयः सज्जनानां मानवतायाः ईश्वरीयता प्राप्तुं समयः भवति। एषः एव समयः परमेश्वरस्य सत्यस्य सिद्धीकरणस्य समयश्च भवति। अस्मिन् काले अत्र अतीव अद्वितीयः इतिहासः सम्पाद्यते। प्लूटोतः देवलोक पर्यन्तं कोटिकोटि योजना कोटिकोटिवर्षाणां दीर्घयात्रायाः मध्ये पृथिव्याः एते कतिचन दिवसाः अतीव विचित्रं इतिहासं जनयन्ति। यतः एषः एव मनुष्यस्य ईश्वरस्य च प्रथमसमागमस्य रोमाञ्चकारी इतिहासः अस्ति। एषः विस्मयकारी इतिहासः भविष्यस्य पृथिव्याः निर्दोषजनानां हंसस्य कूपं दास्यति। ते निर्दोषाः जनाः चिन्तयन्ति यत् किं पृथिव्याः एतादृशाः मृषावादिनः खगाः हिंसकाः दुष्कृताः धार्मिकाः जनाः च आसन् ये स्वस्य जन्मदाता प्राणदाता सर्वस्य पितुः ईश्वरस्य विरुद्धं एतावत् हिंसकरूपेण विद्रोहं कृतवन्तः। यतः एषा घटना न धार्मिक ग्रन्थस्य कथा वा न काल्पनिक कथा वा अपितु सत्यवार्ता अस्ति। वर्तमानकालस्य ईश्वरस्य विश्वासं कुर्वन्तः धार्मिकाः अपि एकस्मिन् दिने समाचारद्वारा इदं वार्तायां पश्यन्ति यत् तेषां ईश्वरः स्वर्गात् पृथिव्यां आगतः। सा सुन्दर्याः शरीरे आसीत्। सा 80 वर्षं यावत् अत्र भ्रमणं कुर्वती जनान् कथयति स्म, अहं भवतः परमेश्वरः, अहं भवतः परमात्माः, अहं भवतः क्राइष्टः, अहं भवतः अवतारः अस्मि। अहमेव यस्य कृते त्वं प्रार्थयसि, यस्य कृते त्वया एतानि बृहत् प्रार्थनाभवनानि निर्मिताः। यत् साध्येतु यूयं मानवजातेः जनाः गतवर्षसहस्राणि यावत् सहस्राणि लक्षशः प्रयत्नानि कुर्वन्ति स्म, अन्वेषणं कुर्वन्ति स्म, ग्रन्थानि शास्त्राणि पठन्ति स्म, साधनानि कुर्वन्ति स्म, तपस्या कुर्वन्ति स्म, यत् किमपि शास्त्रेषु लिखितम् आसीत् तत् कुर्वन्ति स्म, यत् किमपि उक्तवान् तत् कुर्वन्ति स्म, प्रवचनं शृणोति स्म, तीर्थस्थानेषु अन्वेषणं कुर्वन् आसीत्। अहमेव भवता अन्विष्यमाणः अधुना अहम् अत्र अस्मिन् पृथिव्यां अस्मि। मम वचनं शृणु। मम अन्तःकरणे भवद्भ्यः बहु वस्तूनि लाभप्रदः वक्तव्यानि सन्ति। कथं भवान् महान् भवितुम् अर्हति इति अहं वदिष्यामि। अहं भवन्तं बहु बुद्धिमान् कर्तुम् इच्छामि। एतेषां पुस्तकानां प्रचारकानां च ज्ञानेन सहस्रगुणाधिकं ज्ञानी भवितुमर्हति येन भवन्तः स्वयमेव द्रष्टुं शक्नुवन्ति यत् कुत्र सुखम् अस्ति कुत्र दुःखम् अस्ति च। भवन्तः स्वस्य भविष्यस्य निर्णयं कर्तुं शक्नुवन्ति। अहम् अन्यग्रहात् आगच्छामि। अहं देवलोकात् आगतः यत् त्वं स्वर्गं वैकुण्ठ देवलोक सत्यलोक निर्वाण वा मोक्षस्थानम् इति अपि वदसि। अहं भवतः वास्तविक मातुः परिचयं कर्तुम् आगतः। अहं भवतः वास्तविक जीवनदातुः परिचयं कर्तुम् आगतः। अहं तव पृथिवी मातुः आश्चर्यजनकं रहस्यं वक्तुम् आगतः अस्मि। पृथिव्यां कश्चित् अपि जनः न तु तस्याः शरीरे निवसन्तं ब्रह्मा परमात्मस्य वचनं शृणोति न च तस्य परमात्मायै विश्वासं करोति। जनाः तां सामान्यरूपिणी स्त्रियं पश्यन्ति। तस्योपरि न कश्चित् धर्मवेषः, न कश्चित् सम्प्रदायः, न कश्चित् सङ्घटनः, न कश्चित् गुरुः तस्या परमात्मने मान्यति। अतएव अनेक धर्मस्य जनाः तत् अवतारं स्वधर्मे परिणेतुं प्रयतन्ते। अनेके बाबाजनाः तं शिष्यं कर्तुं प्रयतन्ते। स्वधर्मः पन्थः वा संस्थापक बाबा कियत् महान् आसीत् इति तस्य स्वप्रचारं कर्तुम् आरभन्ते। परन्तु तां सुन्दरी स्त्रियं न श्रुत्वा, तस्याः जन्ममरणादिगुह्यं न ज्ञात्वा, तस्याः विश्वासं त्यक्त्वा तया सह एतादृशं विचित्रं निर्मामः व्यवहारः कुर्वन्ति, एतादृशः यत् कोऽपि कल्पयितुम् अपि न शक्नोति।
एते सर्वे पृथिव्याः धार्मिकाः स्व अवतार सह द्रोह कुर्वन्ति यतो हि तस्याः दृश्यमान शरीरं तेषां धर्मग्रन्थेषु शास्त्रेषु यथा लिखितं तथा नास्ति। अनेक ग्रंथेषु अपि लिखितम् अस्ति यत् स्वर्गलोकात् आगच्छन् ईश्वरः स्त्रियाः शरीरे न भविष्यति, केवलं पुरुषः एव भविष्यति। अनेक धर्मेषु स्त्रियः अशुद्धाः इति मन्यन्ते। स्त्रियाः प्रार्थनासभा प्रवेशः निषिद्धः अस्ति। स्त्रियाः शरीरे भवितु कारणात् अर्धाः जनाः तत्काले तस्या त्यागं कुर्वन्ति। अत्र सुन्दररूपाः धर्माः असत्यपूर्णाः सन्ति। सर्वेषां डीएनए इत्यस्य प्रत्येकं तन्तुषु असत्यं भवति। उदाहरणतया एकः बाबा उष्णं द्रवितं मोम कपासविटेन सह मिश्रयित्वा शीते कठिनं करोति। सः तत् विटं मृत्तिकादीपे स्थापयति। ततः सः तस्मिन् दीपे जनसामान्यस्य पुरतः मूत्रणं करोति। ततः सः माचिसशलाकायाः विटं प्रज्वालयति। कार्पासः मोमेन सिक्तः इति कोऽपि न जानाति स्म। प्रेक्षमाणः जनः तं बाबा सिद्धं घोषयति। यतो हि तस्य पुस्तके लिखितम् अस्ति यत् जनेन्द्रियतः तैलं निःश्वासं कृत्वा तत् तैलं मूत्ररूपेण निष्कासनं कुण्डलिनी साधनाद्वारा महात्मायाः सिद्धेः प्रमाणम् अस्ति। तदा एव तस्य बाबस्य मन्दिरस्य निर्माणं भवति। लोभीभ्यः अनेके प्रलोभनानि दीयन्ते यत् तस्मिन् बाबा विश्वासेन तेषां मनोरथाः पूर्णाः भविष्यन्ति। सद्यः लक्षकोटिजनाः तस्य अनुयायिनः भवन्ति। किञ्चित् कालानन्तरं च तस्मिन् मन्दिरे कोटिकोटिरूप्यकाणां स्वर्णमुद्राणां गणनाया 50 जनाः दिवारात्रौ व्यस्ताः सन्ति। एषा मर्त्यलोके अनृतशक्तिः। अत्र असत्यात् महत्तरं किमपि नास्ति। एतत् शक्तिशाली असत्यं ईश्वरस्य मुखं 80 वर्षपर्यन्तं निरुद्धं कर्तुं शक्नोति। भवन्तः मा वदन्तु यत्र जनानां कृते मुद्राः पूर्णानि शतानि कन्दुकानि गणयितुं समयः नास्ति, तत्र अस्माकं शास्त्री जी इव जनानां श्रवणस्य समयः कस्य जीवने भविष्यति। एतादृशस्य अपार्थनस्य सम्मुखे स्वर्गात् आगतस्य ईश्वरस्य वा महेशशास्त्रस्य वा किमर्थं श्रोष्यति। यदि कस्यचित् ठग्बाबास्य पार्श्वे 100 किलो सुवर्णः भवति तर्हि जनसमूहः तस्य वचनं श्रोष्यति वा। स्वर्गात् आगत्य स्त्रियाः शरीरे स्थितः धनस्य अभावात् 3 दिवसाः क्षुधार्तः अयं ईश्वरस्य वचनं शृणोति। अत्र मूत्रेण दीपं प्रज्वलितकारक चमत्कारिकस्य बाबस्य मूर्तिचित्रं वा प्रत्येकं गृहे वर्तन्ते। जनाः तं पूजयन्ति, तस्य आरती कुर्वन्ति, तस्मै भोजनम् अर्पयन्ति। अनेकानां धनसम्पन्नजनानां गृहेषु विशाले कक्षे निर्मितं तस्य बाबस्य मन्दिरमपि भवति अस्ति च। एषा मृत्युलोक महोदय। एषा प्राचीन परम्परा अत्र। यह परम्परा अत्र सर्वदा भवति। अस्य व्यवहारस्य विरुद्धं वक्तुं कोऽपि साहसं न कुर्यात्। अतएव यस्याः शरीरे ब्रह्मा परमात्मा स्वर्गलोकात् आगता, तस्याः अपि मुखं निरुद्धं कर्तुं साहसम् आसीत्। एषा परम्परा न उजागरिता, अतएव सा 60 वर्षाणि यावत् अस्मिन् पृथिव्यां जीवितुं समर्था अभवत्। जीसस् अत्र समर्थवानः अभवत्। सः मुखम् उद्घाटितवान्। ये अवतारः तस्य पुरतः आगताः मृत्युलोके सर्वे मुखम् उद्घाटितमात्रेण तादिताः हलालः नष्टाः अभवन्। स्वयं हलालं जातं, परन्तु जनान् तस्य विषये कथयितुं साधु वस्तु आसीत्। अन्यथा मूत्रेण दीपं प्रज्वलितवन्तः बाबस्य अनुयायिनः सदा पर्यन्तं नरकं सडगन्ति स्म। बहुवारं जायन्ते बहुवारं म्रियन्ते च। बहवः दुःखिताः आसन्, दुष्टतया रोदितवन्तः च आसन्। ईश्वरः हलालः जातः एव अर्धाः जनाः तत्क्षणमेव ता बाबायाः मूर्तिं गृहात् बहिः क्षिप्त्वा पृथिव्यां मातुः विश्वासं कर्तुम् आरब्धवन्तः। सत्य सनातन धर्मे विश्वासं कर्तुम् आरब्धवन्तः। अन्यः अर्धः नरके सडगः भवति। यतः एषा दयालुः माता हठमूर्खान् दिव्यात्मलोके नेतुं न शक्नोति। एषः प्रकृतिमातुः नियमः अस्ति। आम्, अस्मिन् जगति सर्वं नियमानुसारं कार्यं करोति। केवलं भेदः अस्ति यत् प्रकृतिमातुः नियमः सिद्धः अस्ति। एषः मृत्युलोकः। अत्र यावत् अधिकं गोपनीय वञ्चना, आडम्बरः च तिष्ठन्ति, तावत् अधिकं निश्चयः भविष्यति।
तत् एव अनृतं न उद्घाटितव्यम्। असत्यद्वारा संप्रदायस्य स्थापना कृतवान् बाबा अपि तत् असत्यं कस्यचित् मृत्युपर्यन्तं न कथयति, मृत्योः अनन्तरं च स्वेन सह नयति। मृत्योः लोके नृते महती महिमा वर्तते। अत्र असत्यं प्रफुल्लितं भवति। अत्र मदरी देवता भवितु ततोपि सुकरण स्यात्। शास्त्रीजी इत्यस्य बहवः शुभचिन्तकाः बहुवारं तस्मै सूचितवन्तः यत् एतानि पार्थिववस्तूनि त्यक्त्वा किञ्चित् माधुर्यपूर्णं चमत्कारं कुर्यात्। तदा एव जनाः तं स्वीकुर्वन्ति। परन्तु नीतिनिपुणः शास्त्रीजी स्वस्य शुभचिन्तकान् अपि वक्तुं न शक्तवान् यत् ईश्वरः तस्मै एतानि धोखाधडीकार्याणि मूलं कर्तुं कार्यं दत्तवान् इति। यदा स्वर्गलोकात् आगतः एतेषां पृथिवीजनानाम् ईश्वरः मानवशरीरेण पृथिव्या परिभ्रमति तदा अस्य ईश्वरस्य मनः पूर्णे जगति जनानां मिथ्याचक्षुषः दृष्ट्वा टिङ् भवति असत्य। कथ्यते यत् अयं परमब्रह्म परमात्मा यदा इदानीं सूर्ये विलीना अतिपुराणी पृथिवी गतवान् तदा सः अत्यन्तं द्वेष्यस्य धर्मस्य सर्वाणि प्रार्थनाभवनानि नाशयित्वा पृथिवी तस्मात् कर्करोगधर्मात् मुक्तिं करिष्यामि इति उक्तवान्। अथ तस्य द्वेषधर्मस्य हिंसकाः जनाः तस्य वधम् अतीव दुःखदं कृतवन्तः। येषुना कथा अतीव पुरातना नास्ति, जनाः अपि तं क्रूररूपेण लम्बयित्वा मारितवन्तः। एतादृशाः केषुत्थान घटना भिन्न भिन्न पृथिवीषु भवन्ति। कथ्यते यत् पूर्वभूमौ एषा दिव्या जनस्य दुर्व्यवहारात् अतीव दुर्हखिता अभवत्। अथ सा स्वस्य वैकुण्ठस्य कीलकं समुद्रे क्षिप्तवती आसीत्। फलतः सा पृथिवी अन्यग्रहस्य मार्गं न गता। तत्रत्यानां जनानां विकासः न अभवत्। ते जनाः स्वर्गं न गत्वा जन्ममरणचक्रे दुःखं प्राप्नुवन्ति स्म। सम्पूर्णस्य सौरमण्डलस्य सन्तुलनं बाधितं जातम्। अतएव केचन जनाः पृच्छिष्यन्ति यत् मंगलग्रहे फोबोस, डेमोस इति चन्द्रद्वयं किमर्थम् अस्ति। एतादृशानि उत्तराणि ज्ञातुं दम्भः, हठः, मूर्खता, न तु विनयः भवेत्। सत्यस्य असत्यस्य च संघर्षे ततः पूर्वं बहुषु पृथिव्या अस्याः सच्चिदानन्दस्य स्त्रियाः हृदयविदारकाः घटनाः अभवन्। ते इतिहासाः अधुना अन्तर्धानं जातं यतः अस्मिन् परिवर्तनशील जगति इतिहासाः अपि कतिपयान् युगान् एव तिष्ठन्ति। वस्तुतः सौरमण्डलस्य सर्वेषां ग्रहाणां कृते एषः आश्चर्यजनकः समयः भवति, यतः अस्मिन् काले सर्वे ग्रहाः स्वमार्गं त्यक्त्वा एकत्र सूर्यं प्रति ग्रहमार्गे अग्रं गन्तुं सज्जाः भवन्ति, परन्तु पृथिव्यां निवसता मनुष्याणां कृते अयं समयः अतीव अद्भुतः, रोमाञ्चकारी, आश्चर्यपूर्णः च भवति अस्ति च। एतादृशः समयः पृथिव्याः इतिहासे एकवारमेव आगच्छति। यतः देवलोकस्य दिव्यात्मानं विहाय केवलं मानवजातिः एव एतां घटनां अवगन्तुं समर्थाः सन्ति। अतएव देवलोकात् ईश्वरः मनुष्याणां मध्ये आगच्छति, स्त्रीशरीरे जन्मयति यत् तेषां प्रौढानां मनुष्याणां कृते एतत् रोमाञ्चकं रहस्यं कथयितुं शक्नोति। सहस्रवर्षेभ्यः मनुष्यस्य स्वप्नः अपि अस्ति यत् यदि ईश्वरः आगच्छति तर्हि सः तस्य सेवा करिष्यति। ते ईश्वरस्य कृते असङ्ख्येन सत्कार्यं करिष्यन्ति। ते ईश्वरस्य प्रीतिं कर्तुं सर्वं त्यागं करिष्यन्ति। यतः अस्मिन् जगतीये महाशक्तयः एतावन्तः आश्चर्यजनकाः कर्माणि कुर्वन्ति। ते यथार्थतया अकल्पनीयरूपेण महतीयः भवितुमर्हन्ति। पृथिव्यां च वर्षसहस्रद्वये एषः एव क्षणः यदा मनुष्यः ईश्वरः च प्रथमवारं मिलन्ति, तथा च यः मनुष्यः स्वं महत् मन्यते सः स्वस्य मूर्खतां दर्शयित्वा विचित्रः इतिहासं निर्माति। इतिहासः निर्मितः यत् ईश्वरः स्वस्य आगमनस्य, स्वस्य सच्चिदानन्दस्य च सहस्राणि प्रमाणानि ददाति, परन्तु अयम् अहङ्कारी पुरुषः सच्चिदानन्दं ईश्वरं स्वीकुर्वितुं सज्जः नास्ति। न च सत्यं प्रमाणं ज्ञातुम् इच्छति, न च तान् ज्ञातुम् इच्छति। अनृतजालेन जनानां मनः वध्वा गृहीतम् अस्ति। अनृतस्य कचरेण मनः पूरितम् अस्ति। अत्र असत्यं परम्परा अस्ति। अथ सर्वे अभिमानिनः जनाः अपि असत्यस्य प्रबलाः समर्थकाः भवन्ति सन्ति च। अतएव वयं जनाः सच्चिदानन्द अवतारं ज्ञातुं न शक्नुमः। अतएव ते ईश्वरस्य सेवा कर्तुं स्थाने तस्य सह एतादृशानि मूर्खतानि कुर्वन्ति यत् बुद्धिमान् जनाः अपि तां घटनां अवगत्य हंसस्य कूर्चाम् अनुभवन्ति।
प्रत्येकस्य पृथिव्याः कोटिकोटियोजनपर्यन्तं दीर्घयात्राया एष एव कालः यदा ईश्वरस्य स्वस्य वचनं सत्यं सिद्धं भवति। ईश्वरः पृथिव्या अवतारण लभते इति दर्शयितुं प्रमाणितुं एषः समयः भवति अस्ति च। भगवान् पृथिव्या आगच्छति, जनानां प्रार्थना शृणोति। ईश्वरः सज्जनानां रक्षणं करोति, सज्जनानां दुःखानि दूरीकरोति। केवलम् अयम् ईश्वरः मनुष्यस्य दुःखं दूरीकर्तुं शक्नोति। केवलम् अयम् ईश्वरः मनुष्याय स्वर्गं, देवलोक, उच्चवर्गं, वैकुण्ठं, मोक्षं वा दातुं शक्नोति। एषः एव समयः ईश्वरं प्रति सिद्धयतु यत् वास्तवमेव एकः महाशक्तिः अस्ति यस्याः कृते एतानि बहवः मन्दिराणि, चर्च मन्दिराणि इत्यादयः निर्मिताः सन्ति भवन्ति। यस्य कृते जनाः तस्याः महाशक्तेः अस्तित्वं सत्यम् इति विश्वासेन जपं, ध्यानं, तपस्या, पाठं, शास्त्राध्ययनं, अन्ये च बहूनि सत्कार्याणि कृतवन्तः। स्वर्गः अस्ति, मोक्षः अस्ति, वैकुण्ठः अस्ति, नरकः अस्ति, स्वर्गः अस्ति, अन्ततो गत्वा सत्यं च विजयते। अयं समयः ब्रह्माण्डस्य विशेषतया पृथिवीजगति मध्ये अतीव रोमाञ्चकारी भवति अस्तिष्ठ यतोहि एषः एव समयः ईश्वरस्य कृते मानवजाति कथयतु यत् या महाशक्तिः तेषां कृते विगत सहस्रवर्षेषु एतावन्तः धर्माः, सम्प्रदायाः, पन्थाः इत्यादयः निर्मिताः सन्ति, सा एव सत्यः, सा एव महाशक्तिः अस्ति ITI प्रमाणितं भवति। एषा महाशक्तिः मनुष्यस्य कल्पितस्य अपेक्षया कतिपयानि सहस्रगुणानि अधिका महान् भिन्नः अस्ति विषयः येषां कृते जनाः साधुः, महात्मा, त्यागिनः, एकान्तवासिनः भवन्ति तथा च येषां विषये ज्ञानिनः, ध्यानिनः, विज्ञानिनः, पुण्याः जनाः अपि अन्येभ्यः कथयन्ति येषां श्रद्धा अस्ति, ईश्वरः अस्ति, भद्राः भवन्तु यतः सज्जनाः भद्रं कर्तुं पृथिव्या आगच्छन्ति। ईश्वरः वस्तुतः अस्मिन् काले मानवशरीरे पृथिव्या भ्रमति। तस्मात् अपि महत्तरं आश्चर्यं यत् पृथिव्या कोऽपि व्यक्तिः तस्मिन् सत्ये ईश्वरे विश्वासं न करोति। एषः पृथिव्या आश्चर्यैः परिपूर्णः समयः भवति अस्तिष्ठ। एषा एव महाशक्तिः जगत् चालयति खलु महति। अयम् आत्मा एव परमपिता, परमेश्वरः, सर्वशक्तिमान्, सर्वज्ञ नाम्ना अपि उच्यते। केवलम् अयं परमपिता परमात्मा एव अस्य जगतः सर्वेषां रहस्यानां कारणानि जानाति यतोहि एषः एव आत्मा अस्य जगतः निर्माणं कृतवान्, एतत् जगत् चालयति, तस्मिन् परिवर्तनमपि आनयति। अयम् आत्मा न केवलम् अस्मिन् जगति पवित्रतमः आत्मा अस्ति अपितु शास्त्री जी इत्यनेन अपि उक्तम् अयम् आत्मा अपि अस्याः पृथिवीमातुः आत्मा अस्ति। यावत् भूमाता यावत् भूतोऽयम् आत्मा अपि सम्मेहेत्। पृथिवी माता यथा शुद्धा, पविताः अयम् आत्मा अपि समं शुद्धः पवित्राः। विश्वे मातुः पवित्रतरः कश्चित् नास्ति, अतएव अयम् आत्मा स्त्रियाः शरीरे जन्यति। एतत् माता, देवी माता, जननी, देवी माता वा इत्यपि कथ्यते। सहस्रवर्षेभ्यः अनन्तरं यदा पृथिवी मातुः बालकाः स्वपृथिवीमात्रम् अवगन्तुं समर्थाः भवन्ति तथा च यदा अस्याः माता स्वसन्ततिभ्यः अतीव महत्त्वपूर्ण किमपि वक्तव्यं भवति तदा सा एत्या एव आत्मायाः स्त्रियाः मुखेन कथयति यानि रहस्यानि अस्याः पृथिवीमाता अस्माकं शास्त्रीजी प्रति कथितानि, कथं एषा माता अस्मान् प्लूटोग्रहात् अत्र आनयत्, तदन्तरे कदा, कुत्र, कुत्र किं कथं जातम्, किमर्थं जातम् इत्यादि एतानि सर्वाणि अस्याः दिव्यस्य मुखात् रहस्यानि कथितानि। पृथिवीमाता अमावस्या जन्मना सह आगामी परिवर्तनस्य रहस्यं, स्वर्गजगति सत्प्राणानां कृते दिव्यशरीरदानस्य रहस्यं च केवलम् अस्याः दिव्यस्त्रीद्वारा प्रकाशितवती अस्ति। पृथिवीमाता अस्याः दिव्यस्य मुखेन शास्त्रीजी कथितवती अस्ति। सम्पूर्ण जगत् चालयतु सर्वजीवानां पोषणार्थं च निरन्तरम् उत्पद्यमानस्य पृथिवीमातुः केन्द्रे अत्यन्तं उष्णचन्द्रस्य सर्वाणि अज्ञात गुप्तानि शास्त्रीजी इत्यस्मै एतस्याः दिव्यस्य स्त्रिया कथितानि अस्याः पृथिवीमातुः स्वर्गात्मना च न भेदः। एतौ समानो आत्मा एव परं ब्रह्म परमात्मा। एतदपि रक्षकम्। एतेन जनानां हितं भविष्यति। एते एव जनानां इच्छा पूरयन्ति। एतत् जनानां दैवम् अस्ति।
एषा माता अपि मोक्षदात्री अस्ति। परन्तु दुःखदं यत् पृथिव्याः जनाः यथा एव ज्ञायन्ते यत् तेषां ईश्वरः अत्र आगतः तथा एव मनुष्यः एतत् सर्वम् अवगत्य स्वीकुर्वति तदा एव मनुष्यस्य दुःखानि गच्छन्ति किन्तु तत्क्षणिकं विनाशमपि आगच्छति। एतैः अस्य शरीरस्य नेत्रैः एता भव्यन् वार्ताम् आनन्दयितुं समयः अवशिष्टः न भवति नास्ति। यतः दुःखालय नाम्नः अस्मिन् ग्रहमार्गे सुखं नास्ति। सुखाय सद्यः पुण्यबालका दिव्यालय वैकुंठ लोके नयति।